अष्टांग हृदय सूत्र स्थाने द्वितीय अध्याय दिनचर्या अध्याय अर्थात दिनचर्या अध्याय व्याख्याश्यामः इतिहस्माहु आत्रयादयो महर्षयः ब्राह्मे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः शरीर चिंता निर्वर्त्य कृत शौच विधिस्ततः अर्कन्य ग्रोध खदिर करंज ककुबादिजं प्रात भुक्त्वा च मृद्वग्रं कषाय कटुतिक्तकं कनिन्य ग्रसमस्थौल्यं प्रगुणं त्वादशाङ्गुलं भक्षये दंत पवनं दंत मांसानि बाधयन् नाद्याद जीर्णवमथो श्वास कास ज्वरादिति तृष्णास्य पाकहन्नेत्र शिरः कर्णामयी च तत् सौवीरञ्जनं नित्यं हितं अक्ष्णो ततो भजेत् चक्षुतेजुमयं तस्य विशेषाश्लेष्मतो भयं योजयेत् सप्तरात्रिस्मात् श्रावणार्थं रसाञ्जनं ततो नावनगण्डूष धूमताम्बूलभाग् भवेत् ताम्बूलं शतपित्ताश्र रुक्षोत्कुपित चक्षुषां विषमूर्छामदार्तानां अपथ्यं शोषिणामपि अभ्यङ्गमाचरीत् नित्यं स जराश्रमवातः दृष्टि प्रसाद पुष्ट्यायुः स्वप्नसूत्वत्वदाढ्यकृत् शिरः श्रवणपादीषु तं विशेषेण शीलयेत् वर्ज्योभ्यङ्गः कफग्रस्त कृतसंशुद्ध्यजीर्णिभिः लाघवं कर्म सामर्थ्यं दीप्तोऽग्निमेदसः क्षयः विभक्त घन गात्रत्वं व्यायामादुपजायते वातपित्तामयी बालो वृद्धो जीर्णी च तं त्यजेत् अर्धशक्त्या निषेव्यस्तु बलिभिः स्निग्धभोजिभिः शीतकालेव सन्ते च मन्दमेव ततोऽन्यदा तं कृत्वा नु सुखं देहं मर्दयेच्च समन्ततः तृष्णाक्षयः प्रतमको रक्तपित्तं शमः क्लमः अतिव्यायामतः कासो ज्वरछर्दिश्च जायते व्यायामजागरध्वस्त्री हास्यभाष्यादिसाहसम् गजं सिंह इवाकर्षन् भजन्नति विनश्यति उद्वर्तनं कफहरं मेदसः प्रविलायनं स्थिरीकरणं मंगानां त्वक्प्रसादकरं परं दीपनं वृष्यमायुष्यं स्नानं ऊर्जाबलप्रदम् कण्डूमलश्रमस्वेद तन्द्रात्रिर्दाह पाप्मजित् उष्णाम्बुनाधः कायस्य परीशीको बलावहः तेनैव तुत्तमाङ्गस्य बलहृत्केशचक्षुषां स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु आत्मानपि न साजीर्ण भुक्तवत्सु च गर्हितं जीर्णे हितं मितं चाद्या न वेगानिरयेत् बलात् न वेगितोऽन्यकार्यः स्यात् नाचित् वा साध्यमामयं सुखार्थः सर्वभूतानां मतः सर्वः प्रवृत्तयः सुखं च न विना धर्मात् तस्मात् धर्म परो भवेत् भक्त्या कल्याणमित्राणि सेवेतेतरदूरगः
हिंसस्ते यान्यथा कामम् पैशुन्यं परुषान्नते संभिन्नलापं व्यापादम् अभिध्यां दृग्विपर्ययम् पापं कर्मीति दशधा काय वाङ्मानसे त्यजेत् अवृत्ति व्याधि शोकार्तान् अनुवर्तेत शक्तितः आत्मवत्सततं पश्येत् अपि कीटपिपीलिकम् अर्चयेतेव गो विप्र वृद्धवैद्य नृपातिथिन् विमुखान्नार्थिनः कुर्यात् नावं मन्येत न क्षिपेत् उपकार प्रधानः स्यात् अपकार परैप्यरो सम्पद्विपत्स्वेकमना हेताविर्षित् फलेन तु काले हितं मितं ब्रूयात् विंसवादी पेशलम् पूर्वाभिभासि सुमुखः सुशीलः करुणामृदुः नैकः सुखी न सर्वत्र विश्रब्धो न च शङ्कितः न कञ्चिदात्मनः शत्रुम् नात्मानं कस्यचिद् रिपुं प्रकाशयेत् नापमानं न च निःस्नेहतां प्रभुः जनस्याशयमालक्ष्य यो यथा परितुष्यति तं तथैवानुवर्तेत पराराधन पण्डितः न पीडयेदिन्द्रियाणि न चैतान्यति लालयेत् त्रिवर्गशून्यनारम्भं भजित्तं चाविरोधयन् अनुयायात् प्रतिपदं सर्वधर्मेषु मध्यमम् नीचरो मनखश्मश्रु निर्मलाङ्गिग्रमलायनः स्नानशीलः सुसूरभिः सुवेशोऽनुल्वणोज्ज्वलः धारयेत् सततं रत्न सिद्धमन्त्रमहौषधिः सातपत्रपदत्राणो विचरेत्युगमात्र दृक् निशीचात्ययिके कार्ये दण्डी मौली सहायवान् चैत्यपूज्य ध्वजाशस्त छायाभस्म तुषा शुचीन् नाक्रामि शर्करालोष्ट बलिस्नानभुवो न च नदीतरेन्न बाहुभ्यां नाग्निस्कन्दमभिव्रजेत् सन्दिग्धनावं वृक्षं च नारोहेद्दुष्टयानवत् नासंवृतमुखः कुर्यात् क्षुतिहास्य विजृम्भणम् नासिकां न विकुष्णीयान् नाकस्माद् विलिखेद् भुवम् नाङ्गिचेष्टत विगुणं नासितोत्कटकश्चिरं देहवाक्चेतसां चेष्टः प्राक्श्रमाद्विनिवर्तयेत् नोर्ध्वजानुश्चिरं तिष्ठेत् नक्तं सेवेत न द्रुमं तथा चत्वर चैत्यान्त चतुष्पथ सुरालयान् सुनाटवीशून्यगृह श्मशानानि दिवापि न सर्वथेक्षेतनादित्यं न भारं शिरसा वहेत् निक्षेत प्रततं सूक्ष्मं दीप्ता मेध्या प्रियाणि च मद्यविक्रय सन्धान दाना दानानि नाचरेत् परो वातात परज तुसार परुषानिलान् अनृजुः क्षपथोद्गार कास स्वप्नान्न मैथुनं कूलछायां नृपद्विष्टं व्यालदंष्ट्रिविषाणिनः हीनानार्याति निपुण सेवां विग्रहमुत्तमैः
संध्या स्वव्यवहार स्त्री स्वप्नाध्ययन चिंतनम शत्रु सत्र गणाकीर्ण गणिका पणिकाशनम गात्र वक्त्र नखीर्वाद्यं हस्तकेशावधूननम तोयाग्निपूज्य मध्येन यानं धूमं शवाश्रयम् मद्याति शक्ति विश्रम्भ स्वातंत्र स्त्रीषु च त्यजेत् आचार्यः सर्वचेष्टासु लोक एव हि धीमतः अनुकुर्यात्तमेवातो लौकिके अर्थे परीक्षकः आर्द्र संतानता त्यागः काय वाक्चेत सांगदमः स्वार्थ बुद्धिः परार्थेषु पर्याप्तमिति सद्वतम् नक्तं दिनानि मीयान्ति कथं भूतस्य संप्रति दुःखभाग्ना भवेतेवं नित्यं सन्निहित स्मृतिः इत्याचारः समासेन यं प्राप्नोति समाचरन् आयुरारोग्यमैश्वर्यं यशो लोकांश्च शाश्वतान् इति श्रीवैद्यपति सिंहगुप्त सुनु श्रीमद्वाग्भट विरचितायाम् अष्टांग हृदय संहितायाम् सूत्रस्थाने दिनचर्या नाम द्वितीयो अध्यायः।